प्रणामः आचार्य। हरि ओं छात्राः, प्रणामः। अद्य वयं व्याकरणं पठामः। तत्पूर्वं प्रार्थनां कुर्मः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। भो छात्राः, हार्दं स्वागतम्। अद्य वयं व्याकरणविभागे विभक्तीनां विषये परिचयं प्राप्नुमः, कारकाणां विषये परिचयं प्राप्नुमः। विभक्तयः कारकाणि एतेषां विषये अद्य अहं पाठयामि। भवन्तः जानन्ति छात्राः, विभक्तयः कति सन्ति? 7 भवन्ति। प्रथमा विभक्तिः, द्वितीया विभक्तिः, तृतीया विभक्तिः, चतुर्थी विभक्तिः, पंचमी विभक्तिः, षष्ठी विभक्तिः, सप्तमी विभक्तिः इति 7 विभक्तयः सन्ति। संस्कृते 6 कारकाणि सन्ति। तेषां नामानि परिचयरूपेण वदामि। कर्तृकारकं, कर्मकारकं, करणकारकं, संप्रदानकारकं, अपादानकारकं, अधिकरणकारकम् इति 6 कारकाणि सन्ति। 7 विभक्तयः सन्ति, 6 कारकाणि सन्ति संस्कृते। अस्तु, इदानीं क्रमशः वयं पठामः। विभक्तयः 7, कारकाणि 6। तर्हि का विभक्तिः, किं कारकं भवति इति अत्र भवन्तः पश्यन्तु। प्रथमा विभक्तिः भवति कर्तृकारकं, द्वितीया विभक्तिः भवति कर्मकारकं, तृतीया विभक्तिः भवति करणकारकं। पुनश्च वयम् अग्रे पश्यामः। चतुर्थी विभक्तिः संप्रदानकारकं भवति, पंचमी विभक्तिः अपादानकारकं भवति, षष्ठी विभक्तिः कारकं न भवति, केवलं सम्बन्धं सूचयति। सप्तमी विभक्तिः अधिकरणकारकं भवति। एवं 7 विभक्तयः 6 कारकाणि च सन्ति। षष्ठी विभक्तिः कारकं न भवति छात्राः। अस्तु, एतेषां 6 कारकाणां नामानि बहु सुलभतया स्मर्तुं कश्चन उपायः अस्ति। पाठयामि, शृण्वन्तु। त्रिवारं क क क इति लिखन्तु। अनन्तरं दान दान इति अन्ते भवति शब्दद्वये। पुनश्च अन्तिमपदस्य आरम्भं भवति अ इति। अन्तिमद्वयोः पदयोः आरम्भः अ इत्येव भवति। अस्तु, इदानीं क क क दान दान अ इति किञ्चित् स्मरन्तु। तदनुसृत्य कर्तृकर्म करण, संप्रदान अपादान, अधिकरण इति स्मरन्तु। पुनः एकवारं कर्तृकर्म करण, संप्रदान अपादान, अधिकरण। केवलम् एतावत् सूत्ररूपेण स्मरन्तु। पुनः एकवारं पाठयामि। कर्तृकर्म करण, संप्रदान अपादान, अधिकरण। एवं 6 कारकाणि भवन्ति। इदानीं पश्यामः वाक्यं कथं वयं रचयामः इति। अत्र पश्यन्तु, अपूर्णवाक्यमस्ति, केवलं मूलरूपाणि सन्ति। तत्र कथं पूर्णं कुर्मः, वयं पूर्णवाक्यं कुर्मः। प्रप्रथमं वयं क्रियापदं स्वीकुर्मः। यच्छ इति अपूर्णक्रियापदमस्ति, तत्र यच्छति इति पूर्णं कुर्मः। किमर्थं यच्छति इत्युक्ते, कर्तृपदे अथवा अत्र सब्जेक्ट् रूपेण श्रीधर इति पदमस्ति खलु। अहम् अस्ति चेत् यच्छामि इति क्रियापदं वयं लिखामः। अथवा त्वम् अस्ति चेत् सब्जेक्ट् अथवा कर्तृपदे वयं सि, यच्छसि इति लिखामः। किन्तु अत्र कर्तृपदमस्ति श्रीधर इति। अतः लेट् अस् स्टार्ट् वित् यच्छति इति। इदानीं यच्छति मीन्स् टु गिव्। अत्र कश्चन अर्थः अस्ति अस्मिन् वाक्ये, नाम अपूर्णवाक्यं। कः अर्थः?
पश्यन्तु अत्र यच्छति means to give. If somebody is giving something, so who is giving? अत्र कः यच्छति इति प्रश्नं कुर्मः. श्रीधरः यच्छति. श्रीधरः is the subject. श्रीधरः यच्छति. पश्यन्तु सः किमपि यच्छति. कुत्र यच्छति? मार्गे यच्छति. मार्ग इति पदमस्ति. मार्गे इति करोमि तदा पूर्णं भवति. पुनश्च मित्र अस्ति. मित्राय टु हिस् फ्रेंड. मित्राय इति करोमि तदा पूर्णं भवति. श्रीधरः मार्गे मित्राय यच्छति इति अभवत्. पुनश्च पुस्तक इति अस्ति खलु. पुस्तकं किं यच्छति? पुस्तकं यच्छति इति अस्ति. पुनश्च स्यूत इत्यस्य. स्यूत नाम बैग इत्यर्थः आङ्ग्लभाषायां. he takes a book from his bag. Sridhara is taking a book from his bag and he is giving it to his friend. पश्यन्तु अयम् अर्थः अस्ति स्यूतात् from his bag. स्यूतात् सः कथं यच्छति? केन यच्छति? he is using his hand to give. अतः हस्तेन यच्छति. पश्यन्तु इदानीं पूर्णम् अभवत् वाक्यम्. श्रीधरः सब्जेक्ट अस्ति. मार्गे that is the location अस्ति. where is he giving? मार्गे. to whom does he give? मित्राय अस्ति. पुनश्च पुस्तकं. what is he giving? पुस्तकं. from where does he take his book? स्यूतात् अस्ति. पुनः with the help of his hand he is giving. नाम हस्तेन यच्छति. एवं वाक्यं पूर्णम् अभवत्. इदानीं पश्यामः. प्रप्रथमं क्रियापदं स्वीकृत्य अहं सर्वाणि पदानि योजयामि. श्रीधरः यच्छति. मार्गे यच्छति. मित्राय यच्छति. पुस्तकं यच्छति. स्यूतात् यच्छति. हस्तेन यच्छति. पश्यन्तु इदानीं 6 वाक्यानि सन्ति. अत्र 6 वाक्यानि. एवम् अत्र 6 कारकाणि सन्ति. अहम् अन्यत् एकम् उदाहरणं स्वीकरिष्यामि. शिव पुत्र गृह पाठ लिख इत्यस्ति. Shiva's son is reading a lesson in his house. That's what we are going to tell. अस्तु कथं वदामः संस्कृतेन? अस्तु इदानीं प्रप्रथमं क्रियापदं स्वीकुर्मः. सदापि संस्कृते क्रियापदं प्रथमं. First we have to focus on the क्रियापदम्. As usual लिखति. Somebody is writing. कः लिखति? नाम पुत्रः. Who is पुत्रः? शिवस्य. Whose son is writing? Shiva's son is writing. शिवस्य पुत्रः. Okay. शिवः न लिखति. शिवस्य पुत्रः लिखति. पुनश्च कुत्र लिखति? लोकेशन् अस्ति. गृहे लिखति. किं लिखति तत्र? पाठं लिखति. पश्यन्तु पूर्णं वाक्यं सिद्धम् अस्ति. शिवस्य पुत्रः गृहे पाठं लिखति. इदानीं छात्राः अहम् अत्रापि प्रथमं लिखति इति स्वीकरिष्यामि. तत्र वाक्यानि रचयामि. शिवस्य लिखति. पुत्रः लिखति. गृहे लिखति. पाठं लिखति. इदानीं पश्यन्तु. शिवस्य लिखति. You will not be able to understand the meaning of this sentence. It is not the correct sentence. That means the word Shashti Vibhakti word Shivasya is Shashti Vibhakti word will not be having the direct relation with the verb. अर्थात शिवस्य लिखति इति वाक्यं शुद्धं नास्ति. अतः वाक्यं साधु नैव. पुत्रः लिखति एतत् सर्वं भवति. अतः षष्ठी विभक्तिः कारकं नास्ति. अर्थः अवगतः. इदानीम् अग्रे गच्छामः. पश्यन्तु प्रत्येकं स्वीकुर्मः. कर्तृकारकम् अथवा प्रथमाविभक्तिपदं कर्तृकारकं भवति. आङ्ग्लभाषया कर्ता इत्यस्य सब्जेक्ट इति वदन्ति अथवा एजेंट अथवा one who is going to do, doer. When you ask the question who is doing that work, पश्यन्तु यच्छति. Ask the question किमिति? कः यच्छति? Who is giving? Then you will get the answer. Look at that. श्रीधरः यच्छति. कः यच्छति? श्रीधरः यच्छति. The answer which you get, that is only the subject अथवा कर्तृपदम अथवा कर्तृकारकम. He is the agent here, one who is going to do the work. अस्तु इदानीं
द्वितीयं पश्यामः द्वितीया विभक्तिः अस्ति वे टु यूस् द्वितीया विभक्तिः कर्मकारकम् द्वितीया विभक्ति कर्मकारकम् अस्ति कर्मकारकं नाम ऑब्जेक्ट देयर विल बी एन ऑब्जेक्ट बिफोर द वर्ब सामान्यतः क्रियापदात् पूर्वं भवति पश्यन्तु when you ask the question what now yachati giving who is giving Sridhara is giving Sridhara yachati what is he giving the answer which you will get that is only karmapada what is he giving kim yachati saha pustakam yachati खलु अतः पुस्तकम् इति पदं द्वितीया विभक्तिः भवति पुस्तकम् इति कर्मपदं द्वितीया विभक्तिः अस्तु अग्रे पश्यामः करणकारकम् तृतीया विभक्तिः अस्ति करणकारकम् नाम उपकरणम् इति वयं संस्कृते वदामः उपकरणम् मीन्स् टूल्स् अथवा इन्स्ट्रुमेंट तृतीया विभक्तिः इस् कॉल्ड एस् इन्स्ट्रुमेंटल केस by अथवा with इति उपयुज्य वयं वाक्यं रचयामः क्रियापदमस्ति यच्छति सः केन यच्छति he takes help to do that work कथं यच्छति केन यच्छति सः हस्तेन यच्छति श्रीधरः केन यच्छति श्रीधरः हस्तेन यच्छति अतः हस्तपदम् इस् करणकारकम् इन्स्ट्रुमेंटल केस हस्तेन यच्छति अस्तु छात्राः अग्रे गच्छामः चतुर्थी विभक्तिः अस्ति सम्प्रदानकारकम् सम्प्रदानकारकम् चतुर्थी विभक्तिः नाम अत्र किमपि दानं भवति इट इस् कॉल्ड एस् डेटिव केस इन इंग्लिश टू और फॉर इति वयम् उपयोगं कुर्मः पश्यन्तु पुनः यच्छति इति स्वीकुर्मः क्रियापदं श्रीधरः यच्छति टू whom does he give अस्तु कस्मै यच्छति इति प्रश्नं कुर्मः उत्तरं भवति कस्मै यच्छति मित्राय यच्छति अतः द वर्ड मित्र शब्द is being used in chaturthi vibhakti because it is dative case he is giving it to his friend so mitraya yachati danam karoti astu agrimam karakam pashyamah apadanakarakam ablative case iti vadanti angla bhashaya astu panchami vibhakti bhavati atra nama from iti vayam upayogam kurmah he is coming from his house a fruit is falling from the tree अत्र पंचमी विभक्ति भवति falling from the tree वृक्षात् अतः एव अत्रापि यच्छति श्रीधरः is giving श्रीधरः यच्छति पुस्तकं यच्छति खलु कस्मात् यच्छति from where स्यूतात् यच्छति साधु उत्तरमस्ति स्यूतात् यच्छति अतः स्यूतात् इति पदं पंचमी विभक्ति अस्ति अपादानकारकं भवति अग्रिमं कारकमस्ति अधिकरणकारकम् अन्तिमकारकमस्ति अधिकरणकारकम् अत्र सप्तमी विभक्तिः भवति अधिकरणं नाम आश्रयः अथवा लोकेशन् इन और एट इति वयम् आङ्ग्लभाषायाम् उपयोगं कुर्मः अत्र यच्छति नाम दान इति कार्यं प्रचलति कः यच्छति श्रीधरः यच्छति कुत्र यच्छति सः तर्हि वेर इज ही गिविंग on his way marge yachyati saptami vibhakti bhavet marge where there is a locative case or some location we are showing tatra samskrite saptami vibhakti bhavati etat adhikarana karakam iti bhavati अस्तु प्रियाः छात्राः तर्हि पुनरपि स्मरामः एवं श्रीधरः यच्छति मार्गे यच्छति पुनः मित्राय यच्छति पुस्तकं यच्छति स्यूतात् यच्छति हस्तेन यच्छति श्रीधरः मार्गे मित्राय पुस्तकं स्यूतात् हस्तेन यच्छति इति पूर्णं वाक्यम् अत्र सर्वाणि कारकाणि सन्ति एवं वयं कारकाणां नामानि स्मरामः वाक्ये उपयोगं कुर्मः धन्यवादः प्रियाः छात्राः वदामि संस्कृतं नमामि भारतम् अस्तु शुभं भूयात् धन्यवादः आचार्य।